अथ षष्ठः सर्गः। लङ्कायाम् तु कृतम् कर्म घोरम् दृष्ट्वा भयावहम् राक्षसेन्द्रो हनुमता शक्रेणेव महात्मना अब्रवीद्राक्षसान् सर्वान् ह्रिया किञ्चिदवाङ्मुखः धर्षिता च प्रविष्टा च लङ्का दुष्प्रसहा पुरी। तेन वानरमात्रेण दृष्टा सीता च जानकी। प्रासादो धर्षितश्चैत्यः प्रवरा राक्षसा हताः। आविला च पुरी लङ्का सर्वा हनुमता कृता। किं करिष्यामि भद्रम् वः किं वो युक्तमनन्तरम्। उच्यताम् नः समर्थम् यत्कृतम् च सुकृतम् भवेत्। मन्त्रमूलम् च विजयम् प्रवदन्ति मनस्विनः। तस्माद्वैरोचये मन्त्रम् रामम् प्रति महाबलाः। त्रिविधाः पुरुषा लोके उत्तमाधममध्यमाः। तेषाम् तु समवेतानाम् गुणदोषौ वदाम्यहम्। मन्त्रस्त्रिभिर्हि संयुक्तः समर्थैर्मन्त्रनिर्णये। मित्रैर्वापि समानार्थैर्बान्धवैरपि वाधिकैः। सहितो मन्त्रयित्वा यः कर्मारम्भान् प्रवर्तयेत्। दैवे च कुरुते यत्नम् तमाहुः पुरुषोत्तमम्। एकोऽर्थम् विमृशेदेको धर्मे प्रकुरुते मनः। एकः कार्याणि कुरुते तमाहुर्मध्यमम् नरम्। गुणदोषौ न निश्चित्य त्यक्त्वा दैवव्यपाश्रयम्। करिष्यामीति यः कार्यमुपेक्षेत् स नराधमः। यथे मे पुरुषा नित्यमुत्तमाधममध्यमाः। एवम् मन्त्रोऽपि विज्ञेय उत्तमाधममध्यमः। ऐकमत्यमुपागम्य शास्त्रदृष्टेन चक्षुषा। मन्त्रिणो यत्र निरतास्तमाहुर्मन्त्रमुत्तमम्। बह्वीरपि मतीर्गत्वा मन्त्रिणामर्थनिर्णयः। पुनर्यत्रैकताम् प्राप्तः समन्त्रो मध्यमः स्मृतः। अन्योन्यमतिमास्थाय यत्र सम्प्रतिभाष्यते। न चैकमत्ये श्रेयोऽस्ति मन्त्रः सोधम उच्यते। तस्मात् सुमन्त्रितम् साधु भवन्तो मतिसत्तमाः। कार्यम् सम्प्रतिपद्यन्तमेतत् कृत्यम् मतम् मम। वानराणाम् हि धीराणाम् सहस्रैः परिवारितः। रामोऽभ्येति पुरीम् लङ्कामस्माकमुपरोधकः। तरिष्यति च सुव्यक्तम् राघवः सागरम् सुखम्। तरसा युक्तरूपेण सानुजः सबलानुगः। समुद्रमुच्छोषयति वीर्येणान्यत्करोति वा। तस्मिन्नेवम् विधे कार्ये विरुद्धे वानरैः सह। हितम् पुरे च सैन्ये च सर्वम् सम्मन्त्र्यताम् मम। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षष्ठः सर्गः।